अंतिमपंक्ति अत्र दूर आसंदम स्वीकृत आगे तद अक्षिकक्षमध्ये एतस्य प्रशिक्षणशिबिरस्य भवताम् एतस्य गणस्य प्रशिक्षणस्य मुख्यं प्रयोजनं किम् शिबिरचालनं सर्वेषां मनसि अयं विषयः स्पष्टतया अस्ति भवन्तः शिबिरचालनप्रशिक्षणाय अत्र आगतवन्तः न वा शिबिरचालनप्रशिक्षणप्राप्तौ लक्ष्य पूर्ण जाता पूर्ण इत पर करीय कि शिविर चालनीय अवत्सु कति जना एतादृशा सी आगमना पूर्व मनसि स्पष्ट विचारः आसीत् यत् अत्र प्रशिक्षणं प्राप्य अहं पुनः स्वस्थानं गत्वा सम्भाषणशिबिरे शिक्षकरूपेण शिबिरपाठनं करोमि इति कति जनानां मनसि स्पष्टमासीत् यदा कदापि हस्तम् उपरि करोति दक्षिणहस्तम् उपरि करोति वामहस्तं न शुभकार्यं दक्षिणहस्तेन करोति सत्यं इदानीम् इतरेषाम् अत्र आगमनानन्तरं स्पष्टता भवति शिबिरं चालनीयम् इदानीम् अन्ये अपि ये हस्तमुपरि न कृतवन्तः भवन्तः अपि इतः गत्वा शिबिरं चालयितुम् इच्छन्ति सम्यक् उत्तमं कार्यकर्तृत्वस्य संस्कृतभारत्यां कार्यकर्ता सर्वाणि कार्याणि करोति परन्तु सर्वेष्वपि कार्येषु श्रेष्ठं कार्यं पाठं संस्कृतभारत्याः जीवितोद्देशः कः संस्कृतभारत्याः जीवनस्य उद्देशः संस्कृतभारत्याः पृच्छन्नस्मि व्यक्तेः न संस्कृतभारत्याः जीवन उद्देशः अन्यः सम्यक् आनेतुम् अस्तु अन्यः कार्यकर्तुं निर्माणं अन्यः प्रसारणम् अन्यः संस्कृतभारत्याः जीवितोद्देशः जीवन उद्देशः संस्कृतभारत्याः मुख्यं कार्यं जनानां संस्कृतशिक्षणं जनानां संस्कृतपाठनं तदर्थं संस्कृतभारती जीवति सर्वेषां जनानां संस्कृतपाठनं एतत् संस्कृतभारत्याः मुख्यकार्यं तर्हि सर्वेषां जनानां संस्कृतपाठनाय अस्माकं प्रधानं साधनं किम् सर्वेषां संस्कृतपाठनाय अस्माकं मुख्यं साधनं किम् सम्भाषणशिबिरम् एतदस्माकं प्रधानम् उपकरणं प्रधानं साधनं सर्वेषां जनानां संस्कृतशिक्षणाय मुख्यम् उपकरणं मुख्यं साधनं सम्भाषणशिबिरम्
एतस्य भवनस्य कृते प्रवेशद्वाराणि कति सन्ति? पश्यतु इतस्ततः दृष्ट्वा वदतु। त्रीणि सन्ति, अत्रैकं तत्रैकं तत्रैकं न एकं तत्रैकम् अस्ति। अहं पुस्तकम् इदानीं सन्ति, परन्तु द्वाराणि त्रीणि द्वाराणि सन्ति, द्वयं विहितमस्ति, एकम् उद्घाटितमस्ति। सम्यक्। प्रधानं द्वारं किं? तत् प्रवेशद्वारं, प्रधानप्रवेशद्वारं तत्र अस्ति न वा? संस्कृतभवनं वयं निर्मास्यामः अस्माकं सर्वेषां प्रयत्नेन परिश्रमेण, संस्कृतभाषीजनानाम् एकं संस्कृतभवनं निर्मास्यते इति चिन्तयति। तस्य संस्कृतभवनस्य संस्कृतभाषीजनानां संस्कृतभवनस्य प्रवेशद्वारं किम्? सम्भाषणशिबिरं। संस्कृतभवनस्य संस्कृतराष्ट्रस्य मुख्यं प्रवेशद्वारं सम्भाषणशिबिरम्। इदानीं एक अशीतितमे वर्षे आरब्धं कार्यम्, एकाशीतितमे वर्षे जून् मासे सम्भाषण, जुलै मासे एतस्य आरम्भः अभवत् सम्भाषण संस्कृतकार्यस्य जून् मासे। एतावती त्रयस्त्रिंशत् वर्षाणि अभवत्। त्रयस्त्रिंशत् वर्षेषु इदानीं संस्कृतभारतीकार्यं त्रयोदशदेशेषु त्रिसहस्रस्थानेषु प्रसृतम् अस्ति। त्रिसहस्रस्थानेषु पञ्चसहस्राधिककार्यकर्तारः निरन्तरं कार्यं कुर्वन्ति। एककोटि अधिकजनानां संस्कृतशिक्षणम् अभवत्। एकलक्षाधिकशिक्षकाणां प्रशिक्षणम् अभवत्। पञ्चशताधिकपुस्तकानां प्रकाशनम् अभवत्। बहूनि एतादृशानि कार्याणि अभवत्। देशे उत्तम संस्कृतानुकूलवायुमण्डलनिर्माणं जायमानमस्ति। बहुषु विश्वविद्यालयेषु अस्माकं पद्धतिम् इदानीं शिक्षणे, संस्कृतशिक्षणे संस्कृतभारतीपद्धत्याः अनुसरणं कुर्वन्तः सन्ति। भारतदेशे बहवः संस्कृतभारतीविषये पि एच् डि रिसर्च् कार्यं कुर्वन्तः सन्ति। संस्कृतभारत्या प्रशिक्षिताः जनाः अत्र संस्कृतभारतीम् आगत्य अत्र शिक्षणं प्राप्य गतवन्तः। सप्तत्रिंशत् देशेषु जनाः सन्ति, सप्तत्रिंशत् देशेषु विश्वे। सो एवं सर्वं कार्यं यत् विस्तृतम्, एतस्य कार्यस्य साधने अस्माकं मुख्यम् उपकरणं किम् आसीत्? दशदिनसम्भाषणशिबिरम्। एतेन उपकरणेन वयम् एतावत् कार्यं कृतवन्तः। उपकरणं ज्ञातवन्तः किल? भवन्तः टिप्पणीं स्वीकुर्वन्ति, टिप्पणीस्वीकरणे उपकरणं किं? लेखनी तथा उपकरणं सम्भाषणशिबिरम् इति एतत् महत् उपकरणं, महत् साधनम्। अद्यपर्यन्तं सम्भाषणशिबिरद्वारा एव कोटि अधिकजनानां संस्कृतशिक्षणं जातं। बहु प्रभावी उपकरणं। स्वातन्त्र्य आन्दोलनसमये महात्मा गान्धी वदति स्म, प्रतिदिनम् अर्धघण्टां यावत् चरकयन्त्रेण तन्तुनिर्माणं करोतु, भारतस्य स्वातन्त्र्यं भवति इति।
सामान्याः जनाः न अवगच्छन्ति स्म। प्रतिदिनम् अर्धघण्टा चरका यन्त्रं चालयति चेत् तत्र तन्तुनिर्माणं करोति चेत् भारतदेशस्य स्वातन्त्र्यं कथं भवति? जनाः न अवगच्छन्ति स्म। परन्तु प्रतिदिनं चरका यन्त्रद्वारा तन्तुनिर्माणसमये तस्य चिन्तनं भारतस्य विषये भवति स्म, परकीयशासनविषये भवति स्म, भारतस्य कार्पासम् इङ्ग्लेण्ड् नीत्वा तत्र वस्त्रनिर्माणं कृत्वा अत्र आनयन्ति, अस्माकमेव वस्तु विदेशं गच्छति, पुनः तत् वयम् अधिकं धनं दत्वा स्वीकुर्मः, एतस्य चिन्तनं भवति स्म, स्वाभिमानस्य जागरणं भवति स्म, स्वदेशीवस्त्रस्य धारणं करणीयं, खादिवस्त्रधारणं करणीयं, स्वाभिमानजागरणं भवति स्म, चर्कायन्त्रद्वारा जनजागरणम् अभवत्, स्वाभिमानजागरणम् अभवत्, जनानां सङ्ग्रहः अभवत्, देशे सर्वत्र आन्दोलननिर्माणम् अभवत्। स्वातन्त्र्य आन्दोलने चरकायन्त्रम् एकम् उत्तम उपकरणम् आसीत्, परन्तु केवलं चरकाद्वारा स्वातन्त्र्यं न अभवत्, एतद् वयम् अवगच्छामः, केवलं चरकायन्त्रेण स्वातन्त्र्यं न अभवत्, परन्तु स्वातन्त्र्य आन्दोलने चरकायन्त्रम् एकम् उत्तमं साधनम् आसीत्, देशभक्तेः प्रतीकः। इदानीमपि पश्यतु भवन्तः, अहं केषुचित् गृहेषु प्राचीन चित्राणि स्थापितानि भवन्ति, पितामहः चरकायन्त्रेण तन्तुनिर्माणं करोति, एकः साङ्केतिकसम्बन्धः, भावनात्मकसम्बन्धः देशेन सह भावनात्मकसम्बन्धः भवति स्म। सम्भाषणशिबिरमपि तथैव, एतस्मिन् संस्कृत आन्दोलने एतत् चरकायन्त्रमिव कश्चन भावनात्मकसम्बन्धः। सर्वः अपि संस्कृतभारतीकार्यकर्ता जीवने अहम् एकवारं सम्भाषणशिबिरं चालयामि। महाबलेश्वरभट्टः इति नाम श्रुतं, महान् वैयाकरणः, तस्य पुस्तकानि अत्र सन्ति। सः आरम्भतः अस्माकं कार्यस्य मार्गदर्शकः। शिबिराणाम् आरम्भः 81 वर्षे अभवत्, पञ्चवर्षाणि यावत् सः अस्माकं मार्गदर्शनं करोति स्म, अस्मान् सर्वान् पाठयति स्म। 5-6 वर्षानन्तरं तस्य मनसि विचारः आगतः, सर्वेपि शिबिरं चालयन्ति परन्तु अहम् अद्यपर्यन्तं न चालितवान्, अहं सर्वदा महाभाष्यं पाठयामि, सिद्धान्तकौमुदीं पाठयामि, शब्देन्दुशेखरं पाठयामि, प्रौढमनोरमां पाठयामि, भवतः नाम किं, भवत्याः नाम किम् इति कदापि न पाठयामि, न पाठितवान्। यथा यूनिवर्सिटि प्रोफेसर् भवति, प्रौढग्रन्थानां पाठः इत्युक्ते यूनिवर्सिटि प्रोफेसर्, भवतः नाम किं, भवत्याः नाम किम् इति शिशुवाटिका पाठः, UKG LKG पाठः। परन्तु महाबलेश्वरमठमहोदयः चिन्तितवान्, अहमपि शिबिरं चालयामि, चालनीयं। सः अपि 80 वर्षे सः अपि सम्भाषणशिबिराणि चालितवान्। महान् विद्वान्, कुटुम्बशास्त्री इति भवन्तः नाम श्रुतवन्तः, प्रोफेसर् कुटुम्बशास्त्री, इदानीं सोमनाथसंस्कृतविश्वविद्यालयस्य वैस् चान्सलर्, पूर्वं सम्पूर्णानन्दसंस्कृतविश्वविद्यालये वैस् चान्सलर् आसीत्, राष्ट्रीयसंस्कृतसंस्थानस्य वैस् चान्सलर् आसीत्, अद्य इण्टर्नेशनल् असोसियेशन् फार् संस्कृत स्टडीस् इत्यस्य विश्वस्तरीयसंस्थायाः अध्यक्षः, गत वर्ल्ड् संस्कृत कान्फरेन्स् द्वयस्य अध्यक्षः, अग्रिम वर्ल्ड् संस्कृत कान्फरेन्स् द्वयस्य अध्यक्षः, सः अपि बहूनि सम्भाषणशिबिराणि चालितवान्, अवगतवन्तः। एतादृशमहामहाजनाः अपि एतानि सम्भाषणशिबिराणि चालितवन्तः। किमर्थं? ते जानन्ति स्म एतत् सम्भाषणशिबिरं संस्कृतस्य पुनरुत्थानकार्ये महत् योगदानं करिष्यति, ते अपि वाञ्छन्ति स्म यत् अहं मम जीवने सम्भाषणशिबिरं न चालितवान् इति न भवेत्, अहमपि चालयामि। अद्यापि ते अभिमानेन वदन्ति, अहं सम्भाषणशिबिरं चालितवान्।
अहम संभाषण शिबिर से कार्यकर्ता संभाषण शिबिर से शिक्षक रूपेण पाठम कृतवान तादृश महांत विद्वांस अपि वदन्ति संभाषण शिबिर चालन विद्युते जीवन से किंचन पुण्य कार्य महत् कार्य अहम जीवने एक महत् कार्य कृतवान इति ते चिन्तयन्ति संभाषण शिबिर चालन मात्रेण तादृश विदुषां मनसि अपि अहम जीवने महत् किंचन कार्य कृतवान इति एक धन्य भावना वयम् एतत् सर्वम् अवगच्छामः संभाषण शिबिरम् कियत् महत्वभूतम् इति लोक संग्रह लोक शिक्षण लोक संस्कार इति शब्दत्रय अस्ति तदेव लोक इत्युक्ते जना इति जनसंग्रह जनशिक्षण जनसंस्कार इत्यपि वक्तुं शक्यते लोक संग्रह लोक शिक्षण लोक संस्कार अथवा जनसंग्रह जनशिक्षण जनसंस्कार अस्माकं कार्यं किम् इति पृच्छति चेत् एतदेव जनसंग्रह संस्कृत पठनाय जनाः आनेतव्याः संग्रहणीयाः संस्कृत शिक्षणाय संस्कृत कार्याय तेषां पुनः शिक्षणं करणीयं भाषाशिक्षणं शास्त्रशिक्षणं करणीयं पश्चात् तेषां जीवन संस्कार करणीयः जीवने दृष्टिः दातव्या जीवने समर्पण भाव आनेतव्य तेषां जीवने ऐक्य भावना आनेतव्य संघटनस्य महत्व बोधनीय मम अनुगुणं समाजः जीवनं न समाजानुगुणं मम जीवनं भवेत् इतरेषाम् अनुगुणम् अहं जीवनं करोमि मम अनुगुणं इतरे जीवनं कुर्युः इति न एतादृशसंस्कारः एतादृशी दृष्टिः दातव्या तदेव लोकसंस्कारः लोकसङ्ग्रहः लोकशिक्षणं लोकसंस्कारः अस्माकं कार्यस्य भागः भागत्रयं तदपि कार्यं कर्तुं संभाषणशिबिरम् उत्तमं साधनम् संभाषणशिबिराणां द्वारा जनानां सङ्ग्रहः भवति तेषां शिबिराणां द्वारा भाषाशिक्षणं भवति केवलं भाषाशिक्षणं न संभाषणशिबिरे वयं जनानां संस्कारमपि दद्मः लघुलघुलघुरूपेण परोक्षरूपेण सूक्ष्मतया उदाहरणार्थं संभाषणशिबिरसञ्चालनसमये पादरक्षाः व्यवस्थितं स्थापनीयाः इति वदामः पुरतः भारतमातुः चित्रं स्थापयामः किमर्थं भारतमातुः चित्रं यच्चित्रम् अन्यत्र कुत्रापि न दृश्यते अत्र केवलं वयं भारतमातुः सन्तानं भारतमातुः परिकल्पना अन्तिमदिने समर्पणं समाजनिधि समर्पणं करोतु शुल्कं न समर्पणम् सर्वं संस्कारस्य भागः तत्र एतदपि अस्माभिः अवगन्तव्यं संभाषणशिबिरचालनमित्युक्ते भाषाशिक्षणमात्रं न जीवनदृष्टिः दातव्या शिक्षार्थिभ्यः तेषु स्वाभिमानजागरणं करणीयं विचारः दातव्यः सर्वेषां सुखाय मया जीवनं करणीयम् इति दृष्टिः दातव्या धर्मजागरणं करणीयम् संस्कार तर्हि एवं जनसंस्काराय संभाषणशिबिरम् एकम् उत्तमं साधनम् सर्वदृष्ट्या चिन्तयतु स्वस्य दृष्ट्या अपि अत्र वयं यावन्तः स्मः भवतु नाम वयं विद्युत् स्वार्थिनः एव स्मः स्वार्थदृष्ट्या उत्तम सात्विकस्वार्थं मम विकासः भवेत् इति स्वार्थम् उत्तमं तादृश सात्विकस्वार्थमुत्तमं मम ज्ञानं वर्धेत इति स्वार्थम् उत्तमं मम कौशलानि वर्धेरन् उत्तमस्वार्थम् उत्तमं
एवं ज्ञान कौशल प्रेरणादि गुणानां स्वस्य वर्धनाय यदि प्रयत्नः कर्तुं इष्यते तर्हि संभाषण शिविर चालनम् एकम् उत्तम अवसरः। कथं शिविरे शिविर चालने तेन अस्माकं बहूनि कौशलानि वर्धन्ते। कानि कौशलानि वर्धन्ते? उदाहरणार्थं सर्वेषां सम्मुखे स्थित्वा पाठनं बहुवीनां गृहिणीनां अभ्यासः न भवति, भाषणस्य सभायां भाषणस्य अभ्यासः न भवति, बहूनां बालानां सभायां भाषणस्य अभ्यासः न भवति। शिबिरचालनेन लघु लघु गणे शिबिरचालनेन इतरेषां पुरतः भाषणस्य अभ्यासः भवति, धैर्यम् आगच्छति, प्रथमं आत्मविश्वासः आगच्छति, तृतीयं पाठबिन्दवः ये सन्ति ते सर्वे पाठबिन्दवः मनसि स्मर्तव्याः, मनसि स्मृत्वा गत्वा पाठनीयं, स्मरणकौशलस्य वर्धनं भवति। बिन्दूनां व्यवस्थितरूपेण मनसि स्थापनस्य अभ्यासः भवति, प्रथमं स्वागतं गीतम् अभिवादनं नमस्ते नमस्कारः भवतः नाम किं भवत्याः नाम किं मम नाम परस्परं परिचयः एवं सर्वं भवति किल बिन्दवः, ते बिन्दवः चित्रवत् मनसि स्थापनीयाः, स्मरणकौशलस्य अभ्यासः भवति, उपस्थापनकौशलं प्रश्नकरणकौशलं पाठ्योपकरणप्रदर्शनकौशलं कक्ष्यानियन्त्रणकौशलं विनोदकौशलम् एवं बहूनां कौशलानां वर्धनं भवति। बहूनां कौशलानां कथाकथनकौशलं कथाकथनम् इति किञ्चन कौशलं प्रभावीरूपेण कथा वक्तव्या, गीतगानकौशलं स्किल्स्, सम्भाषणशिबिरचालनेन उत्तमशिक्षकः भवितुं प्रयत्नं करोति चेत् शिबिरचालनेन कार्यकर्तुः बहूनि कौशलानि वर्धन्ते। किञ्च शिक्षकस्य भाषाविकासः भवति। वयं दृष्टवन्तः प्रशिक्षणवर्गः दशदिन एवम् आवासीयप्रशिक्षणवर्गः भवति, किञ्चित् किञ्चित् वदतु, बहु वक्तुं न शक्नोति इति चिन्तयतु, तदनन्तरं दशदिनसम्भाषणशिबिरम् एकं चालयतु, शिक्षकरूपेण पाठं करोतु, दशदिनाभ्यन्तरे सः धाराप्रवाहरूपेण वक्तुं समर्थः भवति। बहवः BA MA शास्त्री आचार्यकक्षासु पञ्चवर्षाणि अष्टवर्षाणि संस्कृतं पठन्ति, तदनन्तरमपि संस्कृतेन वक्तुं न शक्नुवन्ति, परन्तु एकं सम्भाषणशिबिरं शिक्षकरूपेण पाठनं करोतु, दशदिनाभ्यन्तरे सः धाराप्रवाहं वक्तुं समर्थः भवति, तस्य अभ्यासः। तत्र वदन्ति कर्णाटके एव एका उक्तिः अस्ति, तत् ग्रीष्मकाले गोपालः महिषाणां चर्मणि विद्यमानरोमाणि निष्कासयति छुरिकया, तस्मिन् सन्दर्भे वाक्यं रोमहोमन्तो इव कथ्यन्तो हरिताकृते, एवं करणेन रोमाणि गच्छन्ति वा न वा, यदा तिनुनं छुरिका एवं करणेन तीक्ष्णा भवति। एवं बहूनाम् अस्माकं ममापि प्रथमसम्भाषणशिबिरेण द्वितीयसम्भाषणशिबिरेण जनानां संस्कृत अभ्यासः भवति वा न वा, यदा तिनुनं अस्माकं संस्कृत अभ्यासः भवति। एवं तर्हि सम्भाषणशिबिरचालनेन अस्माकं भाषाज्ञानम् उत्तमं भवति, सम्भाषणकौशलम् उत्तमं भवति, पाठनकौशलम् उत्तमं भवति, विविध कौशलानि आयान्ति, तदपि प्रयोजनमस्ति, तदर्थमपि अस्माभिः सर्वैः सम्भाषणशिबिराणि चालनीयानि।
पुनश्च समाजे अद्य याः कुरीतयः सन्ति जातिभेदः मतभेदः उच्चनीचभेदः स्पृश्यास्पृश्यभेदः बहुविधभेदभावनाः सन्ति भाषाभेदभावना प्रान्तभेदभावना सर्वविधभेदभावनानां निवारणं कृत्वा ऐक्यभावना आनयने भावैक्यनिर्माणे सामरस्य निर्माणे सम्भाषणशिबिरम् उत्तमं साधनम् अस्माकं कक्षायां सर्वे भागं वहन्ति जातिभेदः लिङ्गभेदः मतभेदः नास्ति सर्वे उपविश्य स्नेहेन एकम् उदाहरणं वदामि मैसूरुनगरस्यैव उदाहरणं द्व्यशीतितमे वर्षे 1982 अत्रैव इतः 3 किलोमीटर् दूरे अस्माकं सम्भाषणशिबिरमस्ति अस्माकं सम्भाषणशिबिरतः 6 मासपूर्वं चिन्मयगीताज्ञानयज्ञः यदा अभवत् तदा दलितबान्धवाः समीपे एक दलितबस्ति अस्ति ततः दलितबान्धवाः गत्वा चिन्मयमिशन् शाम्याना भगवद्गीता सर्वं दत्तवन्तः ज्वलनं कृतवन्तः परन्तु तस्मिन्नेव परिसरे अनन्तरम् अस्माकं सम्भाषणशिबिरम् अभवत् शिबिरस्य अन्तिमदिने एकः रैल्वे अधिकारी दलितबन्धुः समारोपाय आगतवान् तत्रापि शिबिरचालने बहु कष्टमासीत् आरम्भदिने अस्माकं कार्यकर्ता यदा पूर्वमेव अस्माभिः सूचना प्रेषिता एकं तथा कथित उपेक्षितबन्धूनां कृते तेषां वसतिप्रदेशे शिबिर आयोजनं क्रियताम् शिबिर एकं शिबिरं गृहिणीनां कृते एकं शिबिरं सार्वजनिकानां कृते प्रातः एकं शिबिरं तथा उपेक्षितबन्धूनां कृते आयोज्यताम् इति उक्तं तेषां वसतिप्रदेशे इति यदा मैसूर् आगत्य पृष्टं शिबिरम् आयोजितं महाआयोजितं कुत्र कुत्र सेवाबस्तिमध्ये उपेक्षितबस्तिमध्ये आयोजनं कृतं वा अत्र समीपे शिवमन्दिरे आयोजनं कृतं शिवमन्दिरे किमर्थं बस्ति मध्ये अन्तः करणीयं खलु तदा यः संयोजकः आसीत् सः उक्तवान् वयं तत्र न गच्छामः ते अत्र आगच्छन्तु तदा सः बोधितः वयं ते इति भेदः न कर्तव्यः वयम् इति एक एव शब्दः सहस्रवर्षेभ्यः तत्र न गतम् इदानीं गच्छामः तत्र मध्ये प्रथमदिने शिवमन्दिरे शिबिरम् अभवत् परन्तु द्वितीयदिनतः वयं बस्तिमध्ये एका व्यायामशाला आसीत् व्यायामशालायाम् अशोकनगर इति तत्र व्यायामशालायां शिबिरम् अभवत् प्रथमदिने केवलं 5-6 जनाः द्वितीयदिने 10 जनाः तृतीय अनन्तरम् अन्तिमदिने 100% जनाः आसन् सर्वत्र बस्तिमध्ये ते उत्सव आचरणं कृतवन्तः सः अधिकारी आगत्य साक्षात् समारोपसभायां रोदनं कृतवान् अश्रुसहितम् अहं चिन्तितवान् अमुकजातिमध्ये मम जन्म इति कारणेन एतस्मिन् जन्मनि संस्कृतपठनभाग्यं नास्ति इति चिन्तितवान् परन्तु भवन्तः आगत्य मम जीवनस्य भाग्यस्य द्वारम् उद्घाटितवन्तः एतादृशानि बहूनि उदाहरणानि सन्ति इदानीमपि यदि वयम् एवम् एतादृशबस्तिमध्ये सम्भाषणशिबिराणि आयोजयामः वैदेशिकैः अत्र समाजे ये भेदाः उत्पादिताः तान् सर्वान् भेदान् वयं निवारयितुं शक्नुमः संस्कृतमाध्यमेन सर्वान् योजयितुं शक्नुमः सो सम्भाषणशिबिरं सामाजिकसामरस्यस्य अपि उत्तमसाधनं सामाजिकसामरस्य निर्माणे
भेदभाव निवारणे